श्री गणेशाय नमः। श्री सदाशिव स्तोत्रम्। नमामि रुद्रं प्रभुमक्षयं तं, नमामि सर्वं शिरसा नमामि, नमामि देवं परमव्ययं तं, उमापतिं लोकगुरुं नमामि, नमामि दारिद्र्यविदारणं तं, नमामि रोगापहरं नमामि, नमामि कल्याणमचिन्त्यरूपं, नमामि विश्वोद्भवबीजरूपं, नमामि विश्वस्थितिकारणं तं, नमामि संहारकरं नमामि, नमामि गौरीप्रियमव्ययं तं, नमामि नित्यं क्षरमक्षरं तं, नमामि चिद्रूपममेयभावं, त्रिलोचनं तं शिरसा नमामि, नमामि कारुण्यकरं भवस्य भयं करं वापि सदा नमामि, नमामि दातारमभीप्सितानां, नमामि सोमेशमुमेशमादौ, नमामि वेदत्रयलोचनं तं, नमामि मूर्तित्रयवर्जितं तं, नमामि पुण्यं सदसद्वयातीतं, नमामि तं पापहरं नमामि, नमामि विश्वस्य हिते रतं तं, नमामि रूपापि बहुनिधत्ते, यो विश्वगोप्ता सदसत्प्रणेता, नमामि तं विश्वपतिं नमामि, यज्ञेश्वरं सम्प्रति हव्यकव्यं, तथा गतिं लोक सदाशिवो यः, आराधितो यश्च ददाति सर्वं, नमामि दानप्रियमिष्टदेवं, नमामि सोमेश्वर तन्त्रतन्त्रं, उमापतिं तं विजयं नमामि, नमामि विघ्नेश्वरनन्दिनाथं, पुत्रप्रियं तं शिरसा नमामि, नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि, नमामि गङ्गाधरमीशमीड्यं, उमाधवं देववरं नमामि, नमाम्यजादि सपुरन्दरादि सुरासुरैरर्चितपादपद्मं, नमामि देवी मुखवादनानां, ईक्षार्थमक्षित्रयतं य एच्छत्, पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। नमामि रुद्रं प्रभुमक्षयं तं, नमामि सर्वं शिरसा नमामि, नमामि देवं परमव्ययं तं, उमापतिं लोकगुरुं नमामि, नमामि दारिद्र्यविदारणं तं, नमामि रोगापहरं नमामि, नमामि कल्याणमचिन्त्यरूपं, नमामि विश्वोद्भवबीजरूपं, नमामि विश्वस्थितिकारणं तं, नमामि संहारकरं नमामि, नमामि गौरीप्रियमव्ययं तं, नमामि नित्यं क्षरमक्षरं तं, नमामि चिद्रूपममेयभावं, त्रिलोचनं तं। शिरसा नमामि। नमामि कारुण्यकरं भवस्या भयं करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमे समुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं। नमामि पुण्यं सदसद्वयातीतं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहु निधत्ते। यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रति हव्यकव्यं तथा गतिं लोक सदाशिवो यः। आराधितो यश्च ददाति सर्वं नमामि दानप्रियमिष्टदेवम्। नमामि सोमेश्वर तन्त्रतन्त्रं उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वर नन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यं उमाधवं देववरं नमामि। नमाम्यजादि सपुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रयतं य एच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्या भयं करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमे समुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं। नमामि पुण्यं सदसद्वयातीतं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहु निधत्ते। यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रति हव्यकव्यं तथा गतिं लोक सदाशिवो यः। आराधितो यश्च ददाति सर्वं नमामि दानप्रियमिष्टदेवम्। नमामि सोमेश्वर तन्त्रतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वर नन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यम् उमाधवं देववरं नमामि। नमाम्यजादीशपुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रयतं य एच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्या भयं करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्वयातीतं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहु निधत्ते। यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथा गतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दानप्रियमिष्टदेवम्। नमामि सोमेश्वर तन्त्रतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वर नन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यम् उमाधवं देववरं नमामि। नमाम्यजादीशपुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रयतं य एच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्या भयं करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्वयातीतं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहुनिधत्ते। यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथा गतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दानप्रियमिष्टदेवं। नमामि सोमेश्वर तन्त्रतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यं उमाधवं देववरं नमामि। नमाम्यजादि सपुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रयतं य एच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्या भयं करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं। नमामि पुण्यं सदसद्वयातीतं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहुनिधत्ते। यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथा गतिं लोकसदाशिवो यः। आराधितो यश्च ददाति सर्वं नमामि दानप्रियमिष्टदेवं। नमामि सोमेश्वर तन्त्रतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यं उमाधवं देववरं नमामि। नमाम्यजादि सपुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रयतं य एच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्या भयं करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं। नमामि पुण्यं सदसद्वयातीतं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहुनिधत्ते। यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथा गतिं लोक सदाशिवो यः। आराधितो यश्च ददाति सर्वं नमामि दानप्रियमिष्टदेवं। नमामि सोमेश्वर तन्त्रतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वर नन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यं उमाधवं देववरं नमामि। नमाम्यजादि सपुरन्दरादि सुरासुरैरर्चितपादपद्मं। नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रयतं य एच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं। नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं। नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्या भयं करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं। नमामि पुण्यं सदसद्वयातीतं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहु निधत्ते। यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथा गतिं लोक सदाशिवो यः। आराधितो यश्च ददाति सर्वं नमामि दानप्रियमिष्टदेवं। नमामि सोमेश्वर तन्त्रतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वर नन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यं उमाधवं देववरं नमामि। नमाम्यजादि सपुरन्दरादि सुरासुरैरर्चितपादपद्मं। नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रयतं य एच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्या भयं करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्वयातीतं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहुनिधत्ते। यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथा गतिं लोकसदाशिवो यः। आराधितो यश्च ददाति सर्वं नमामि दानप्रियमिष्टदेवं। नमामि सोमेश्वर तन्त्रतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यं उमाधवं देववरं नमामि। नमाम्यजादि सपुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रयतं य एच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्या भयं करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्वयातीतं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहुनिधत्ते। यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथा गतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दानप्रियमिष्टदेवं। नमामि सोमेश्वर तन्त्रतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यं उमाधवं देववरं नमामि। नमाम्यजादि सपुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रयतं य एच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्या भयं करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्वयातीतं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहुनिधत्ते। यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथा गतिं लोकसदाशिवो यः। आराधितो यश्च ददाति सर्वं नमामि दानप्रियमिष्टदेवं। नमामि सोमेश्वर तन्त्रतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वर नन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यं उमाधवं देववरं नमामि। नमाम्यजादि सपुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रयतं य एच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्या भयं करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्वयातीतं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहुनिधत्ते। यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथा गतिं लोकसदाशिवो यः। आराधितो यश्च ददाति सर्वं नमामि दानप्रियमिष्टदेवं। नमामि सोमेश्वर तन्त्रतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वर नन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यं उमाधवं देववरं नमामि। नमाम्यजादि सपुरन्दरादि। सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रयतं य एच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि।